नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं। गतकक्षासु अस्माभिः ऋत्वसन्धिविषये केचन नियमाः पठिताः। ऋत्वं कथं भवति इति कृत्वा साक्षात् सकारस्य ऋत्वं भवति बाय ससजुषोरुः इति सूत्रेण। ऋत्वकरणानन्तरं ऋत्वोः अनन्तरं किं किं भवति इति कृत्वा तत्र यकारः एकः ऑप्शन वर्तते, अपरं उत्वम् इति अपरं खलु। उत्वा करणार्थं सूत्रद्वयम् अस्माभिः पठितम्। अतोरोरप्लुतादप्लुते इति एकं सूत्रं, ततः हशीच इति अपरं सूत्रम्। उभयोः सूत्रयोः महत्वम् अथवा तस्य प्रयोजनं किम् इति चेत् सकारस्य स्थाने यः रकारः कृतः तस्य रकारस्य किं करणीयम्, उत्वा, उत्वादेशः अथवा उत्वं करणीयं, तावदेव। तत्तु स्पष्टमासीत्। ह्रस्वाकारात् प्राक् यदि विसर्गात् अथवा रकारात् प्राक् यदि ह्रस्वाकारः अस्ति, ततः अनन्तरं यदि ह्रस्व अकारः वर्तते चेत् तत्र रकारस्य स्थाने उ भवति इति उदाहरणम् अस्माभिः पठितं। शिव र अर्चः, तस्य रकारस्य स्थाने उत्वं भवति, तदा शिव उ अर्चः शिवोर्चः इति अन्तिमं रूपं भवति। कथं भवति प्रक्रियां जानन्ति भवन्तः। ततः द्वितीयम् उदाहरणम् आसीत् शिव र वन्द्यः। रकारः कथम् आगतः, शिवस् इति शब्दः, ससजुषोरुः ऋत्वम् अभूत्, शिवर् वन्द्यः इति। तस्य रकारस्य किं करणीयं, हशीच इति सूत्रेण उत्वं करणीयं, चेत् शिवो वन्द्यः इति रूपं सञ्जातम्। अधुना रकारानन्तरं तस्य रकारस्य यकारादेशः भवति। तस्य कृते पुनः सूत्रद्वयं तत्र आगच्छति, तेषां विषये अधुना चिन्तनं कुर्मः। एकम् उदाहरणम् अस्माभिः पठितम् आसीत् इति मन्ये। एतत् पठितं। भो भगो अघो अपूर्वस्य योषी इति सूत्रं। सूत्रार्थः, एतत् पूर्वस्य रोः स्थाने यकार आदेशः भवति। निमित्तं किम् अत्र, अशि। अशि परे सति भूपूर्वस्य रकारस्य, भगोपूर्वस्य रकारस्य, अघोपूर्वस्य रकारस्य तथा अपूर्वस्य रकारस्य अपि यादेशः भवति इति अर्थः। अशि परे सति स्पष्टम् उदाहरणमपि अस्माभिः पठितं। देवास् इह। देवास् इह अत्र सकारस्य स्थाने प्रथमतया ऋत्वं भवति, ससजुषुरुः। ऋत्वानन्तरम् अनेन सूत्रेण किं करणीयं, भो भगो अघो अपूर्वस्य योषि। अनेन सूत्रेण यदि रकारात् प्राक् ह्रस्वाकारः अथवा दीर्घ अकारः वर्तते, ततः अनन्तरं निमित्तं किम् आवश्यकम्, अश्। यदि अश् निमित्तं वर्तते, नाम यदि स्वरः परे वर्तते अथवा मृदुव्यञ्जने परे सति किं भवति, रकारस्य यकारः भवति। अत्र किञ्चित् परिवर्तनं गत सप्ताहे नाम गतकक्षायां किम् आसीत् अहं न स्मरामि। अत्र किञ्चित् परिवर्तनं मया कृतम्। अस्तु चेत् किं रूपं सञ्जातम् अधुना, यकारसहितं देवा, तत्र यकारः आगतः अनेन सूत्रेण। अधुना तस्य यकारस्य लोपः भवति बाय लोपः शाकल्यस्य। लोपः शाकल्यस्य किं वदति, अवर्णपूर्वयोः यकारवकारयोः। नाम अत्र यकारः अस्ति, यकारः कीदृशः, अवर्णपूर्वयोः। अवर्णपूर्व नाम किम्, अ इति कथनेन अष्टादशभेदानां ग्रहणं तु भवति एव इति कृत्वा ह्रस्वाकारः अपि भवितुमर्हति, दीर्घ आकारः अपि भवितुमर्हति। तस्य अशि परे सति लोपः भवति इति अर्थः। चेत् लोपः क्रियते चेत्
देवा इह इति एकं रूपम्। अयं लोपः शाकल्यमतेन विकल्पेन भवति। शाकल्यमतेन एकदा तस्य लोपः क्रियते चेत् देवा इह, यदि न क्रियते लोपः पाणिनिमते किं रूपं भविष्यति? देवा इह इति पाणिनिमते रूपं भवति। शाकल्यमतेन लोपः, देवा इह इति पाणिनिमतेन यकार तथैव अवशिष्यते, तत्र इकारः तस्मिन् संयोजनीयः तावदेव। अस्तु, अन्यदुदाहरणम् अर्जुनः उवाच, अर्जुनस् उवाच, सकारस्य ससजुषुरुः अर्जुनः ससजुषुरुकरणानन्तरम् अर्जुनर् उवाच इति भवति। रकारस्य भो भगो अघो अपूर्वस्य योषि इति सूत्रेण यकारादेशः अर्जुन य उवाच इति स्थितिः जायते। यकारस्य लोपः भवति बाय लोपः शाकल्यस्य। एकस्मिन् पक्षे लोपः क्रियते चेत् अर्जुन उवाच इति एकं रूपं। यदा लोपः न क्रियते पाणिनिमते किं रूपं भविष्यति? अर्जुन युवाच इति अपि रूपं भवति, किन्तु बहुत्र न उपलभ्यते। प्रसिद्धं किं? शाकल्यमतं प्रसिद्धं, किन्तु न लभते इति न लभते, एतादृगपि रूपं लभते। देव्याः इदम्, इट् बिकम्स् देव्या इदम् इन अनदर पक्ष, देव्या इदम् एवं। एतत्तु नावश्यकं। किमासीत् तत्? एकस्य अभङ्गश्लेषः सभङ्गश्लेषः एवं, तस्य अत्र आवश्यकता नास्ति, मास्तु। अग्रिमं भो भगो अघो अपूर्वस्य योषि इति सूत्रार्थः सः एव, किन्तु भिन्नानि उदाहरणानि अधुना भो इत्यस्य उदाहरणं, भगो इत्यस्य उदाहरणम् अधुना पश्यामः। भोस् अच्युत, भोस् इति भो भगो अघो एते त्रयः अपि सम्बोधनवाचकाः शब्दाः। मया पूर्वमेव उक्तं, भोः इत्यस्य हे इति अर्थः भवति, भगोः इत्यस्य हे भगवन् इति अर्थः भवति, अघः इत्यस्य हे पापी, हे पापिन् इति अर्थः। अधुना प्रथमस्य तत्र भोस् अच्युतः इत्यत्र सकारः वर्तते। सकारस्य किं भवति? ससजुषो रुः, प्रथमं सोपानं खलु, प्रथमं सोपानं। तत्र भोर् अच्युत इति भवति बाय ससजुषो रुः। ततः इदं सूत्रं प्रवर्तते। इदं सूत्रं किं वदति? भो भगो अघो अपूर्वस्य योषि। भो संबंधी यः यकारः अथवा भो पूर्वः यः यकारः, तस्य यकारस्य यादेशः भवति। कदा? निमित्तम् अश्। अधुना अत्र अश् प्रत्याहारस्थ अकारः अस्ति, रकारात् प्राक् भोः अपि अस्ति इति कृत्वा तस्य रकारस्य य कृतः, भो य अच्युत। अधुना तत्र बहूनि सूत्राणि वर्तन्ते लोपस्य कृते। यकारस्य लोपः बहूनि सूत्राणि तत्र विद्यन्ते, तैः सूत्रैः यकारस्य लोपः विधीयते। यथा लोपः शाकल्यस्य इति एकं सूत्रं, तत्र एकः शाकटायनः नाम्ना एकः प्रसिद्धः आचार्यः सञ्जातः, तेषां मते अपि यकारस्य लोपः भवति। ततः अपि गार्ग्यः इति कृत्वा कश्चन आचार्यः, तेषां मते अपि तस्य लोपः भवति। अत्र तत् सूत्रं मया स्थापितं वर्तते। ओतो गार्ग्यस्य लघुसिद्धान्तकौमुदी मध्ये इदं सूत्रं नास्ति, किन्तु तेन सूत्रेण अपि यकारस्य लोपः भवति। शाकल्यमतेन अपि लोपः भवति, पाणिनिमतेन अपि भवति। तस्य कृते अग्रिमं सूत्रम् अधुना आगमिष्यति। ओके, भो य अच्युत इति स्थितिः आसीत्, तस्य यकारस्य लोपकरणार्थम् ओतो गार्ग्यस्य इति सूत्रं भवति, तेन यकारस्य लोपः भवति इति अवगच्छन्तु। ततः अग्रिमम् उदाहरणं, भगो आयाहि, हे भगवन् आयाहि। अथवा अस्माकं लघुसिद्धान्तकौमुदी मध्ये द्वितीयम् उदाहरणं किम् अस्ति? भो अच्युत भगो, भगो किम् आसीत्?
अत्र न दत्तं वा? अत्र भविष्यति, पश्यन्तु। भो देवाः इति प्रथमम् उदाहरणं। भोस् सकारं ऋत्व भोर् इति भवति, रकारस्य यकारादेशः भवति। तत्र अत्र स्थानं न्यूनम् इति कृत्वा मया ऋत्वं न स्थापितं, साक्षात् भोस्, ततः वस्तुतः भोर् इति भवेत्। रकारस्य यकारः भवति, यकारस्य लोपः क्रियते अनेन सूत्रेण, हलि सर्वेषां। सर्वेषां नाम किं? तत्र गार्ग्य इति आचार्यः वर्तते, शाकटायनः इति आचार्यः वर्तते, पाणिनि आचार्यः, तथा अन्ये अपि आचार्याः वर्तन्ते। तेषां मते किं भवति? लोपः भवति। कदा? अशिपरे सति। किन्तु यदि हल् परे वर्तते चेत् सर्वेषां मते लोपः भवति इति विशिष्टं किम्? हलिपरे सति अत्र गतसूत्रे तु अश् इति उक्तमासीत् यकारस्य यकारादेशस्य कृते, किन्तु अत्र किम् उच्यते? यदि तस्य यकारात् अनन्तरं हल् प्रत्याहारस्य कश्चन वर्णः भवति, नाम व्यञ्जनं परिवर्तते चेत् तत्र किं करणीयं? लोपः करणीयः सर्वेषां मते। सर्वे एव वदन्ति अरे लोपं कुर्वन्तु इति। तेन किं? भो देवाः इति रूपं जायते। तत्र भवन्तः लोपशाकल्यस्य वा भवतु, ओतोगार्गस्य वा भवतु, तथा अन्यानि अपि सूत्राणि सन्ति, अहं स्थापयामि, दर्शयामि। व्योर्लघुप्रयत्नतरः शाकटायनस्य इति शाकटायनस्य मतं, लोपशाकल्यस्य इति शाकल्यमहर्षेः मतं, ओतोगार्ग्यस्य इति एकः अपरः आचार्यः, तेषां मते भिन्नानि भिन्नानि मतानि सन्ति, किन्तु सर्वेषां मते यकारस्य लोपः भवति। कदा? यदि यकारात् अनन्तरं हल् वर्णः भवति तदा। अस्तु, द्वितीयम् उदाहरणं। भगोस् नमस्ते। भगोस् इत्यस्य कः अर्थः? हे भगवन् इति अर्थः। अस्तु, तस्य सकारस्य किं करणीयं? सकारस्य ऋत्वं बाय् ससजुषोरुः। तेन किं? भगोर् नमस्ते इति स्थितिः भवति। ततः रकारस्य किं? यकारः यकार बाय् भो भगो अगो अपूर्वस्य योषि अनेन सूत्रेण। यकारकरणानन्तरं तस्य यकारस्य लोपः भवति। कदा? यदा यकारात् प्राक् भो वर्तते अथवा भगो वर्तते अथवा अघो वर्तते अथवा अकार वर्तते, तदा तस्य यकारस्य लोपः भवति। किन्तु निमित्तं किम् अपेक्षितं? परनिमित्तं हलि इति विशेषतया तैः उक्तम्। अत्र पश्यन्तु, भगोय् नमस्ते इति स्थितिः आसीत्। यकारात् प्राक् किम् अपेक्षितं? एतेषु कश्चन एकः आवश्यकः, भगो इति अस्ति इति कृत्वा यकारात् प्राक् भगो प्राप्तं, ततः परं हल् आवश्यकं। हल् अपि अस्ति, नकारः हल् मध्ये आगच्छति इति कृत्वा यकारस्य लोपः भगो नमस्ते इति रूपं जायते। तथैव हे अघो, हे अघोः याहि नाम किं? हे पापिन् गच्छ इति अर्थः। तस्य पुनः स्थितिः तावदेव। अघोस् सकारस्य ऋत्वं ससुजुषुरुः अनेन, रकारस्य यकारादेशः बाय् भो भगो अगो अपूर्वस्य योषि अनेन यकारादेशः। यकारात् अनन्तरं तत्र यदि हल् प्रत्याहारस्य कश्चन वर्णः अस्ति चेत् हलि सर्वेषाम् इति अनेन सूत्रेण किं भवति? लोपः भवति। अवशिष्यते अघो याहि इति। अत्र तु मया एकं भूपूर्वक यकार इत्येव स्थापितं, किन्तु अवगच्छन्तु, भगोपूर्वस्य यकारः, अघोपूर्वस्य यकारः अथवा अकार आकारपूर्वक यकारः। निमित्तं किम् अस्ति अत्र? हलि। समीचीनम्। अस्तु, अधुना समरी अहं करोमि। ऋत्वं भवति। ऋत्वं कदा भवति? सकारस्य ऋत्वं भवति बाय् ससजुषुरुः। अधुना ऋत्वकरणानन्तरं तत्र सूत्रद्वयम् अस्माभिः पठितम्। अतोरोरप्लुतादप्लुते इति एकं सूत्रं, हसिच इति द्वितीयं सूत्रम्। अतोरोरप्लुतादप्लुते किं वदति? यदि रकारात् प्राक् ह्रस्व अकारः वर्तते, रकारात् अनन्तरं यदि ह्रस्व अकारः वर्तते चेत् तस्य रकारस्य उ भवति, उत्वं भवति, उकारादेशः भवति इति एकं सूत्रम्। ततः अनन्तरं किं किं भवति भवन्तः जानन्ति। उदाहरणार्थं बालस् अपि इति रूपं, सकारस्य ऋत्वविसर्गः बाल, रु अपि इति स्थितिः। ततः
अतोरोरप्लुतादप्लुते इति सूत्रेण रकारस्य स्थाने उकारः भवति। बाल उ अपि उकारस्य प्लस अकारस्य अकार प्लस उकारः गुणादेशः आद्गुणः तेन बालो अपि इति स्थितिः। ततः अनन्तरं किं भवति? इङ्गपदान्तादति। इङ्गपदान्तादति अनेन किं भवति? पूर्वरूपं बालोऽपि इति रूपं भवति प्रथमं। द्वितीयं सूत्रं किं? हसि च। हसि च किं वदति? यदा भवन्तः ऋत्वादेशं कुर्वन्ति तस्य रकारस्य पुरतः यदि हस् प्रत्याहारस्थ नाम मृदुव्यञ्जनं यदि अग्रे वर्तते चेत् पुनः रकारस्य उत्वं करणीयं। हाँ, उदाहरणं किं? बालस् गच्छति, ससुजुषुरुः बालर् गच्छति, ततः किं भवति? आद्गुणः। हसि च इत्यनेन उत्वं कृत्वा आद्गुणः भवति। बालो गच्छति। अयं सेपरेट् विषय, भिन्नः विषयः उत्वस्य। अधुना अग्रिमाणि इमानि उदाहरणानि रकारस्य यकारकरणार्थं वर्तते, यकारस्य लोपार्थं वर्तते। तदवगच्छन्तु। कथं? भो भगो अघो अपूर्वस्य योषि इति प्रसिद्धं सूत्रं। भकार क्षम्यतां, भकारः नास्ति, भोस् भगोस् अघोस् इत्यत्र विद्यमानः यः सकारः तस्य किं भवति? सकारस्य ससुजुषुरुः अनेन ऋत्वं भवति। ऋत्वानन्तरम् अनेन सूत्रेण किं क्रियते? भो भगो अघो अपूर्वस्य योषि। अनेन सूत्रेण रकारस्य स्थाने यकारादेशः भवति इति अर्थः। चेत् सर्वत्र भोय भगोय अघोय इति रूपम् अनेन सूत्रेण भवति। तस्य यकारस्य लोपः भवति बाय लोपः शाकल्यस्य। उदाहरणं किं? बालः अथवा बालस् एव प्रथमं सोपानं। सकारस्य ऋत्वं भवति बालर् एव। तस्य रकारस्य स्थाने भो भगो अघो अपूर्वस्य योषि अनेन सूत्रेण किं करणीयं? यादेशः करणीयः। तृतीयं सोपानं किं? बाल य एव। बाल य एव। यकारस्य लोपः भवति केन? लोपः शाकल्यस्य। लोपः शाकल्यस्य किं वदति? यदि यकारः वर्तते अथवा वकारः, किन्तु यकार वकार कीदृशः? अवर्णपूर्वक यकार वकार। अत्र तु यकारः प्राप्तः, यकारात् प्राक् तत्र किं वर्तते? ह्रस्व अकारः अस्ति, नाम अकारः प्राप्तः इति कृत्वा तत्र लोपः शाकल्यस्य भवति। अग्रे किं भवेत्? तत्र अश् प्रत्याहारस्थ कश्चन वर्णः। लोप शाकल्यमते तु अश् प्रत्याहारस्थ कश्चन वर्णः अग्रे भवति, तदा लोपः शाकल्यस्य सूत्रस्य प्रवृत्तिः। अस्तु, अग्रे बाल एव इति एकं, बाल एव इति अपरं रूपं तेन भवति। अन्यदुदाहरणं जनास् एव। सकारस्य ससुजुषुरुः अनेन सूत्रेण ऋत्वं भवति। जनार् प्लस एव इति स्थितिः। तत्र भो भगो अगो अपूर्वस्य योषि अनेन सूत्रेण किं भवति? यकारादेशः भवति। कस्य स्थाने? रकारस्य स्थाने। तेन जनाय एव इति स्थितिः संजाता। जनाय एव। ततः लोपशाकल्यमहर्षिः किं वदति? महर्षि वदति यदि अकारात् प्राक्, क्षम्यतां, यकारात् प्राक् यदि अकारः वर्तते, अकार नाम किम्? अष्टादशधा अकारः स्वीकर्तुं शक्यते। आ अपि तत्र तु इन्क्लूड् भवति एव इति कृत्वा यदि तादृक् यकारः लभ्यते, ततः अनन्तरं यदि अश् प्रत्याहारस्थ कश्चन वर्णः भवति तदा तस्य यकारस्य लोपः भवति इति अर्थः। तेन किं? जना एव। लोपशाकल्यं मतं तु विकल्पेन, नित्यं न। यस्मिन् पक्षे शाकल्यमतेन लोपः भवति तत्र जना एव। यदा शाकल्यमतं न प्रवर्तते तत्र जना एव पाणिनिमतं तु भवति, जना एव। ततः अन्तिमं, यदि हस् प्रत्याहारः अग्रे वर्तते
तदा लोपशाकल्यस्य इत्यस्य प्रवृत्तिर्न तत्र तु भवति एव, किन्तु हलि सर्वेषाम् इति सूत्रेण सर्वत्र एव लोपः करणीयः। अत्र हलि सर्वेषाम् इत्यपि लेखनीयं। मया तत्र स्थानाभावात् न लिखितं, हलि सर्वेषाम् इति भवन्तः ऐड् कुर्वन्तु। अस्तु, उदाहरणं तस्यापि। बालास् गच्छन्ति, बालास् इति बहुवचनं, सकारस्य ऋत्वं बाय् ससजुषो रुः, बाला र गच्छन्ति इति भवति। रकारस्य भो भगो अगो अपूर्वस्य योषि इति सूत्रेण बाला य गच्छन्ति। यकारस्य लोपः बाय् हलि सर्वेषाम् अथवा लोपशाकल्यस्य उभयतः। तेषां मते तु भवति अपि सर्वेषाम् इति उक्तत्वात् हलि सर्वेषाम् इति अपि कर्तुं शक्यते, लोपशाकल्यस्य अपि कर्तुं शक्यते। लोपः करणीयः तावदेव। बाला गच्छन्ति अभूत्। अस्तु, अधुना अस्माभिः रकारस्य स्थाने ये ये आदेशाः भवन्ति तेषां विषये अस्माभिः किञ्चित् चिन्तितम् इतोपि प्रकारः वर्तते। एकवारं पश्यन्तु किं किम् अभूत्। समरी अहम् अत्र प्रदास्यामि। विसर्गः भवति, किन्तु विसर्गः कदा भवति? रकारस्य विसर्गः भवति बाय् खरवसानयोर्विसर्जनीयः, किन्तु रकारकरणात् प्राक् एव तत्र किं किम् अपेक्षते? अयं रकारः कुतः आगच्छति? साक्षात् रेफात् आगच्छति। पदस्य अन्ते यदि रेफः वर्तते ततः साक्षात् रकारः भवति, तस्य रकारस्य विसर्ग इत्यादिकं भवति, तत्तु अपरः विषयः। किन्तु अयं रकारः कुतः आगच्छति? ऐदर् इट् कम्स् थ्रू प्रातिपदिक or sakara will change into rakara, then that ru will change into, ru will remain ra. Then there are some prakriyas. But before changing rakara into visarga, there are some steps. Like there is a rakara will change into ukara by अतोरोरप्लुताद प्लुते इति एकः विषयः अस्माभिः पठितः। उत्वकरणस्य सूत्रद्वयम् अतोरोरप्लुताद प्लुते इति एकं, तथा हसि च इति अपरं सूत्रम्। उभयोः मध्ये व्यत्यासः कः? तत्र रकारः अपेक्षते। रकारात् प्राक् ह्रस्वाकारः तथा रकारात् अनन्तरं ह्रस्वाकारः। तस्य रकारस्य किं भवति? उकारः भवति बाय् अतोरोरप्लुताद प्लुते इति एकः विषयः। ततः रकारात् पूर्वं यदि ह्रस्वाकारः, रकारात् अनन्तरं यदि हश् नाम मृदुव्यञ्जनं, तदापि उत्वम् एव भवति। अतोरोरप्लुतादप्लुते इत्यनेनापि उत्वं, हसि च इत्यनेनापि उत्वं, किन्तु निमित्तम् उभयत्र भिन्नं भिन्नं वर्तते। अत्र अप्लुते नाम किं? ह्रस्व अकारे परे इति निमित्तम्, अत्र तु हसि च इति निमित्तं। तावदेव भेदः, अन्यत् सर्वं सरलम्। अस्तु, उत्वम् अभूत्। अधुना यकारस्य लोपकरणार्थम् इमानि सूत्राणि वर्तन्ते। यकारकरणार्थं किं सूत्रं? भो भगो अगो अपूर्वस्य योषि इति एकमेव सूत्रं। तेन किं भवति? रकारस्य यकारादेशः भवति। यकारकरणानन्तरं तस्य यकारस्य लोपः विधीयते बाय् लोपशाकल्यस्य, ओतोगार्यस्य अथवा हलि सर्वेषां सर्वत्र करणीयं, तावदेव। सर्वेषां मते यदि हल्लु अग्रे वर्तते चेत् सर्वेषां मते यकारस्य किं भवति? लोपः भवति। एतत्तु उत्वस्य तथा यकारादेशस्य समरि। सकारस्य स्थाने ऋत्व भवति, रकारस्य स्थाने ऐदर् देयर वुड बी उत्व और यकार, दैट्स इट। इज दैट क्लियर? यदि प्रश्नाः सन्ति चेत् पृच्छन्तु, अन्यथा अन्यद् विषयं वयम् अधुना स्पृशामः। सन्ति वा प्रश्नाः? सन्ति वा? न सन्ति? समीचीनम्, अग्रे सरामः। Can I ask a question, sir? पृच्छतु। So when we do Visarga Sandhi, if we have been given the word with the Visarga, where do we start? Do we have to go back to the Saroop or where do we start the Prakriya? Sakara. So we go back, make it Sakara and then start the Prakriya, always. Yes. There is no sutra to make
make directly visarga. So there are steps. There will be sakara. Sakara is going to change into rakara by sasujushuruhu. That is first step. Then rakara will change accordingly. Rakara might change into utvam also by ator or plute or hashicha. There are two possibilities. Either that rakara will change into ukara. That is one possibility. That rakara might change into yakara by bho purvasya. That is second possibility. And again there are some changes. Rakara will change into visarga. That is third possibility. Right. Thank you. अग्रिमं सूत्रम् अधुना एकमेव सरलं सूत्रं वर्तते अह्नो रेफादेशः न तु सुपि इति सूत्रार्थः रोः सुपि क्षम्यताम् इति सूत्रं रो असुपि अस्तु सूत्रार्थः कः अह्नो अन्नः रेफादेशः न तु सुपि सुप् प्रत्ययः अग्रे न भवेत् इति ते वदन्ति असुपि इति निमित्तं वदन्ति परनिमित्तम् अन्नः अहन् इति शब्दः तस्य नकारस्य रेफादेशः भवति इति अर्थः अहन् इति शब्दः अहन् तस्य षष्ठी विभक्ति यदि क्रियते चेत् अन्नः अह्नः इति रूपं भवति ते वदन्ति अहन् शब्दसम्बन्धी यः नकारः तस्य नकारस्य किं करणीयं रेफ आदेशः करणीयः अधुना पश्यन्तु रेफ इति स्पष्टतया उक्तं मया अंडरलाइन अपि कृतं रेफ मध्ये तथा ऋत्व मध्ये किञ्चित् व्यत्यासः वर्तते भेदः वर्तते यदि रेफादेशः क्रियते चेत् भिन्नानि सूत्राणि प्रवर्तन्ते यदि ऋत्वं क्रियते चेत् भिन्नं सूत्रं प्रवर्तते यथा ऋत्वं यदि क्रियते चेत् तत्र किं किम् उत्वमपि भवितुम् अर्हति तथा यकारादेशः अपि भवितुम् अर्हति कदा यदा ऋत्वं भवति तदा किन्तु यत्र रेफादेशः भवति तत्र either there would be ref it will remain as it is otherwise it is going to be changed into visarga whenever we do refadesha there are two possibilities either it will remain as it is or second it will change into visarga kharavasani or visarjani there are two possibilities you have to remember let's take अधिकारः पदस्य अधिकारः वर्तते पूर्वत्र सिद्धम् इत्यस्मिन् अधिकारे अहन् इति प्रीवियस् सूत्र वर्तते अहन् इत्यस्य कः अर्थः नकारस्य तत्र आदेशादिकं भवति तत्तु अधुना ततः अहन् इति पदम् अनुवर्तते रोः असुपि अर्थः कः अहन् शब्दसम्बन्धी यः नकारः तस्य नकारस्य स्थाने रेफादेशः भवति किन्तु कदा निमित्तं किं निमित्तम् अपेक्षितं सुप् प्रत्ययः अग्रे न भवेत् इति अर्थः सुप् प्रत्ययः अथवा सुबन्त पदं यदि अग्रे न वर्तते चेत् तत्र किं करणीयं रेफादेशः करणीयः उदाहरणम् अहन् तत्र भेदः प्रीवियस् सूत्रम् आसीत् अहन् तेन सूत्रेण किं क्रियते अहन् इत्यत्र विद्यमानः यः नकारः अहन् इति सूत्रेण तत्र ऋत्वादेशः भवति ऋत्वं भवति ऋत्वं क्रियते चेत् तत्र उत्वं भवति अथवा यकारादेशः भवति तत्तु भिन्नः विषयः किन्तु अत्र अस्मिन् सूत्रे विशेषतया तैः किं प्रतिपाद्यते रेफादेशः तस्य किं प्रयोजनं भवन्तः कालेन ज्ञास्यन्ति एव किन्तु एतद् अवगच्छन्तु अधुना असुपि असुपि नाम किम् अत्र सूत्रे किम् उक्तं तैः रः असुपि असुपि नाम किं सुप्रत्ययं भवन्तः जानन्ति नाम्ना जायन्ति सुबन्तं तिगन्तं च पदसंज्ञं स्यात् सुप्तिगन्तं पदम् इति संज्ञाप्रकरणस्य अन्तिमं सूत्रं पठितं सुप् नाम किं रामः रामौ रामाः रामं रामौ रामान् इत्यादि शब्दरूपाणि यदि चालयितुम् इच्छामः चेत् तेषां कृते तेषां रूपसिद्ध्यर्थं सुप् प्रत्ययाः ऐड् करणीयाः भवन्ति सु औजस् अम् औषस् ते सुबन्तप्रत्ययाः एते किं वदन्ति असुपि असुपि नाम किम् अग्रे सुप् प्रत्ययः न भवेत् इति अर्थः यदि अग्रे सुप् प्रत्ययः अथवा सुबन्त पदं न वर्तते चेत् अहन् शब्दसम्बन्धी यः नकारः
तस्य नकारस्य किं करणीयं रेपः करणीयः पश्यन्तु अहन् अहन् इति शब्दः अहन् इत्यत्र विद्यमानः यः नकारः नकारात् अनन्तरं सुप् प्रत्ययः नास्ति सुप् प्रत्ययः नास्ति नाम किम् अस्ति असुप् वर्तते असुप् यदि अग्रे वर्तते चेत् तस्य नकारस्य किं करणीयम् अहर् ऋत्वं करणीयं रेपः करणीयः इति उच्यते न तु ऋत्वम् अहर् तथैव अहरः अहर् अहर् उभयत्र रकारादेशः करणीयः तेन अन्तिमं रूपं भवति अहरः अहरः नाम किं प्रतिदिनम् इति अस्तु अन्यत् उदाहरणं वर्तते अहन् अधिक गणः अहन् अधिक गणः अहन् इत्यत्र पुनः सुप्रत्ययः अग्रे नासीत् इति कृत्वा तस्य नकारस्य किं करणीयं रेफादेशः करणीयः अहर् इति भवति रकारस्य पुरतः किमपि यदि मृदुव्यञ्जनं भवति तदा रकारस्य किमपि परिवर्तनं न भवति सः तथैव अवशिष्यते अयमेव विशेषः यदि रेफस्य पुरतः मृदुव्यञ्जनम् अस्ति चेत् रेफमध्ये किमपि परिवर्तनं न भवति किन्तु यदि अत्र ऋत्वादेशेन यदि ऋत्वम् आगच्छति रकारः आगच्छति चेत् किं भवितुमर्हति अत्र अधुना अत्र हसि च अनेन सूत्रेण उकारः आगच्छति यदि रेफादेशः अत्र न उच्यते चेत् अयमेव भेदः अभी मैं हिंदी में बताता हूँ मैंने शुरू में ही एक स्लाइड दिखाई थी विसर्ग कहाँ से आता है रकार से आता है रकार कहाँ से आता है दो चीज़ें बताई थी मैंने आइदर इट विल कम थ्रू रेफ और अनदर इट विल कम थ्रू ऋत्वम अभी दोनों में यही अंतर है जब रेफ से कुछ आता है उसके आगे यदि मृदु व्यंजन होता है रेफ के आगे और दोनों का अर्थ रकार ही है लेकिन थोड़ा सा भेद है रकार के आगे यदि मृदु व्यंजन आता है रेफ के आगे यदि मृदु व्यंजन आता है तो वहाँ कुछ भी परिवर्तन नहीं होगा लेकिन बहुत सूक्ष्म अंश है लेकिन यदि ऋत्व के आगे मृदु व्यंजन आता है तो क्या होने लग जाएगा उकार होने लग जाएगा पिछला ही सूत्र हमने पढ़ा हसी च ऐसे वाले सूत्र से क्या बन जाएगा उत्व बन जाएगा उसका सूत्र हमने उदाहरण क्या देखा शिवः वन्द्यः शिवस् वन्द्यः शिव वहाँ सकार की जगह पे ऋत्व हो जाता है ऋत्व के बाद वहाँ उकार यदि वहाँ किसी और सूत्र ने रेफादेश बताया होता ना तो वहाँ शिवर वन्द्य ऐसा का वैसा ही रहता इसलिए उन्होंने जब उन्होंने सूत्रार्थ किया है तो जहाँ ऋत्व की आवश्यकता है वहाँ ऋत्व शब्द स्पष्टतया उन्होंने लिखा है जहाँ रेफ की आवश्यकता है वहाँ रेफ शब्द स्पष्टतया लिखा है उन्होंने तो उन दोनों शब्दों के ऊपर थोड़ा सा ध्यान देना होता है यदि यहाँ इस सूत्र में सूत्रार्थ में यदि रेफादेश ऐसा नहीं बोलते तो क्या आपत्ति आ सकती है उसका मैं उदाहरण दिखाता हूँ यहाँ ऋत्व ऐसा नहीं कहा उन्होंने क्या कहा रेफादेश कहा यदि रेफादेश ऐसा नहीं बोलते यदि वहाँ ऋत्व ऐसा बोलते तो क्या होने लग जाता ऋत्व कहने के बाद वहाँ उत्व आने लग जाता उत्व हो जाने के बाद क्या बन जाता रूप अहोह ऐसा रूप कभी देखने को नहीं मिलता और वो अनिष्ट रूप है ऐसा हमें इष्ट भी नहीं है तो उस उत्व को निवारण करने के लिए उसको बाजू में करने के लिए उन्होंने क्या कहा रेफादेश कहा ये थोड़ा सा इस सूत्र में थोड़ा सा सूक्ष्म अंश है ठीक है तो रेफादेश कहने से क्या क्या हुआ जो बाकी सूत्रों की प्रवृत्ति होने लगी थी हसी च वगैरह सूत्रों की प्रवृत्ति होने लगी थी उस प्रवृत्ति को उन्होंने रिमूव किया उत्व नहीं होगा तो गुणादेश भी नहीं होगा पूर्व रूप भी नहीं होगा तो ऐसा अनिष्ट वाला जो रूप बनता है यदि ऋत्व बोल देते तो अहोह ऐसा अनिष्ट रूप मिलता उस अनिष्ट रूप के वारण के लिए उन्होंने क्या कहा रेफादेश कहा सूत्रार्थ में इतना स्पष्ट है और 1 मिनट बाकी है अभी प्रश्न है इसमें तो पूछिएगा नहीं तो हम अगला तो विषय भिन्न ही आज यही रुकते हैं प्रश्न
प्रश्नाः सन्ति चेत् पृच्छन्तु। अह्नो ते एवढं कळलं नाही. अह्नो नह म्हणजे अवर्ण. हाँ, उन्होंने उन्होंने क्या बताया, अहन अहन इस शब्द का अर्थ है दिन, अहन शब्द का अर्थ होता है दिन। तो अहन शब्द में जो नकार आता है ना, उस नकार की जगह पे उन्होंने रेफ किया, ऋत्व नहीं किया, रेफ किया। अभी प्रश्न आ सकता है, आपने रेफ क्यों बोला, ऋत्व क्यों नहीं बोला? यदि दोनों के बाद अवशिष्ट रकार ही रहने वाला है, रेफ बोलने पर भी रकार ही रहता है, ऋत्व बोलने पर भी रकार ही रहता है, तो आप रेफ क्यों बोल रहे हो, ऋत्व क्यों नहीं बोल रहे हो? तो ऋत्व बोलेंगे तो क्या परेशानी आ जाएगी, वहाँ रकार के बाद दूसरा काम शुरू हो जाएगा उत्व, जब हर्ष नाम मृदु व्यंजन आगे आ जाता है ना। तो उत्व हो जाएगा तो क्या बन जाएगा, अह उ, अह उ। अभी अह इस हकार के बाद अकार है, अकार प्लस उकार दोनों में क्या हो जाएगा, गुण हो जाएगा, अहो शब्द बन जाएगा। अहो शब्द के बाद दूसरा अह शब्द है, ओकार के बाद यदि रस्वाकार आ जाता है तो पूर्व रूप हो जाता है, अहोह, ऐसा अनिष्ट रूप बनेगा। ऐसा रूप हमें कभी भी देखने को नहीं मिलता, अनिष्ट रूप है वो। अनिष्ट मतलब असाधु रूप है।